गादिभिर्नर्वणां श्रुतिभूमासुरो दधातुरः स्वस्तित्या वा पृथिवी शुचेतुना स्वस्तैवायुमुपब्रवामहे। सोमं स्वस्ति भुवनस्य रश्मतिः बृहस्पतिं स्रवगणं स्वस्त्यय आदित्यासो भवन्तु नः शिवे देवानोऽधिका स्वस्तये वैश्वानरो वसुरगणैः स्वस्तये देवावन्द्रभवः स्वस्ति नो रुद्रः पात्रं हसः स्वस्ति मित्रावरुणा स्वस्ति पतिः रेवती स्वस्ति इन्द्रश्चाग्निस्त स्वस्ति पन्थामनुसरेम सूर्याचन्द्रमसा विवां पुनर्दैवाग्रता जानता सङ्गमे स्वस्त्ययनं तार्क्ष्यं अरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरगणं द्रसकं समत्सु बृहद्यशो नावमिवारुहेम अहो मुञ्चमाङ्गिरसङ्गयं च स्वस्यात्रेयं स्वस्ति भयं नो अस्तु। ॐ नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णा प्रज्वालितो ज्ञानमय प्रदीपः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। चतुर्वदनो ब्रह्मादिबाहुर्मनोहरि अभानुलोचनः शम्भुर्भगवन् बादरायणः सुकुरूपो प्रबोधज्ञ सर्वशास्त्रं विशारदम् एतत्कथा प्रकाशेन मदज्ञानं विनाशयः। जयति पाराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं वाङ्मयमृतं जगत्पिबति। बोली श्रीमद्भागवत महापुराण की, श्री वेदव्यास भगवान की जय।